श्रीसूर्याष्टकम् जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजो ह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं
सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं
जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदारक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं
स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च
जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि।
यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि
जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं ह्येकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशं ह्यनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा एकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयोः विद्यमानस्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं तत्त्वमस्यादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाद्यन्तशून्यं च तेजोह्यखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तत्त्ववन्तः
गायन्ति यं रूपकं सामवेदः स्वयं ज्योतिरूपं च सूर्यं नमामि चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्या दिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तव दर्शनमिच्छामि प्रसन्नो भव सर्वदा।